ఈ రోజున మనకు దొరికినటువంటి అవకాశం అమ్మవారి చక్కగా 1000 దీపాల మధ్య ప్రేక్షలు చేసుకుని అమ్మవారికి 1000 నామాలతో 1000 పుష్పాలతో అమ్మవారికి అర్చన కల్పించడం చాలా సంతోషకరం. ఇంకా ఎవరైనా భక్తులు ఈ విధంగా సహస్ర దీపాల మధ్య అమ్మవారి యొక్క సహస్రనామార్చన పూజ చేసుకోవాలి అనుకుంటే రేపు కానీ ఎల్లుండి కానీ ఒక 5 కలిసి రేపు కూడా చేసుకోవచ్చు, సాయంకాలం ఎల్లుండి చేసుకోవచ్చు. ఈ నవరాత్రులలో ఈ 9 రోజుల్లో ఈ రోజు నుంచి నవమి వరకు 5 రోజులు కూడా ఎవరికి ఇష్టం ఉంటే వాళ్ళు ముందుకు వచ్చి చేసుకునే అవకాశం ఉంది. కాబట్టి ప్రతిరోజు కూడా సాయంకాలం చేసుకోవాలనుకుంటే ఈరోజు రేపు చేసుకునే వాళ్ళు ఈరోజు ముందుగా కమిషన్ తెలియజేసి రేపు కూడా కూర్చొని దీపారాధనలో పాల్గొనవచ్చు. జై శ్రీనారాయణ. పురుషార్థ ఆధ్యాత్మిక
ओम
ओम रामाय नमः ओम नराय नमः ओम संज्ञाय नमः ओम सुभद्राय नमः ओम सर्वमंगलाय नमः ओम मंगलाय नमः ओम भद्राय नमः ओम जयाय नमः ओम चित्ताय नमः ओम त्रिपुराय नमः अमृताभराय नमः ओम भास्कराय नमः ओम कामेश्वराय नमः ओम निष्ठाय नमः ओम राम्याय नमः ओम रम्याय नमः ओम पराय नमः ओम सुते नमः ओम शक्तिये नमः ओम जगदे नमः ओम श्यामाय नमः ओम समाय नमः ओम गोविंदाय नमः ओम रमाय नमः ओम वृंदये नमः ओम शांते नमः ओम दान्ते नमः ओम सुते नमः ओम सते नमः ओम विरलाय नमः अच्युतलाय नमः ओम अभयाय नमः ओम वामने नमः ओम गौरी नमः ओम विनाय नमः ओम लक्ष्मी नमः ओम मेघाय नमः ओम सिद्धाय नमः ओम सरस्वती नमः ओम सुधाय नमः ओम स्वाहाय नमः ओम रतिभूषाय नमः ओम वसुविद्याय नमः ओम कृत्ते नमः ओम सहाय नमः ओम शिष्टाय नमः ओम शिष्टाय नमः ओम सुते नमः ओम धात्रे नमः ओम सुधाय नमः ओम रत्नोपने नमः ओम गजाय नमः ओम अमृताय नमः ओम रत्नवजे नमः ओम भारते नमः ओम विराय नमः ओम नीलते नमः ओम केवलाय नमः ओम अनंताय नमः ओम यस्ये नमः ओम कस्ये नमः ओम दुःखे नमः कस्मिताय नमः ओम कस्ये नमः ओम नीलाय नमः ओम वराहाय नमः अमृतोद्भवाय नमः परमविनाशकाय नमः प्रिये नमः ओम प्रिये नमः ओम कामिन्ये नमः ओम विश्वसोदयाय नमः मायाते नमः ओम सकलाय नमः ओम नर्मदाय नमः ओम गोकुलालयाय नमः ओम रथप्रभाय नमः ओम रथेवाश्वतयाय नमः ओम इंदुप्रभाय नमः ओम अद्भुताय नमः ओम श्रिये नमः ओम नामप्रभाय नमः ओम वज्रधराय नमः ओम सर्वभूमिनाय नमः ओम भोगप्रियाय नमः ओम भोगवत्ये नमः ओम भोगेन्द्रशयनाय नमः ओम स्वपूर्णाय नमः ओम रथमध्याय नमः ओम स्थिनादरोहिण्ये नमः ओम सर्वलक्षणारक्षण्याय नमः ओम सर्वलोकवेन्द्रये नमः ओम सर्वोत्कृष्टाय नमः ओम सर्वमये नमः ओम भवनाहारण्ये नमः ओम वेदान्तस्राय नमः ओम ब्रह्मणीये नमः ओम ज्योतिष्मते नमः ओम प्रदाभाय नमः ओम गुणाश्रयाय नमः ओम निराकाराय नमः ओम संहिताय नमः ओम सुमनोत्तराय नमः ओम सर्वाचार्ये नमः ओम प्रीते नमः ओम सर्वमंगलाय नमः ओम विद्याय नमः ओम सर्वमंगलमांगल्याय नमः ओम विश्वासुरपराय नमः ओम प्रकृते नमः ओम विकृते नमः ओम विद्याय नमः ओम सर्वभूतैकपराय नमः ओम सत्याय नमः ओम विभूते नमः ओम सुलभे नमः ओम परमात्मिकाय नमः ओम वाते नमः ओम पद्मलयाय नमः ओम पद्माय नमः ओम सुते नमः ओम स्वाहाय नमः ओम सदाय नमः
Nityam
जय जय हे मधुसूदनकामिनि आदिलक्ष्मी सदा पालय मां आदिलक्ष्मी सदा पालय मां हरिवरवरवरनाशिनि कामिनि नीलसूरिणि वेदमये नीलसमुद्भवमङ्गलरूपिणि मण्डलनिवासिनि मन्त्रनुते मण्डलकायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे
रामचंद्र स्वामी गोविंद। जय बोलो लक्ष्मी माता की सर्वमेवात्मोदे सर्वं जयते आजनताय धीमहि सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महादेवी विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात्। सूर्याय विद्महे रञ्जपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे रञ्जपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। देव्यां सर्वोत्तमदेवस्यान्तपूर्वोऽस्तु भयनन्दायं परं कल्परायं श्रियगन्धारकृत्यमणिकुर्वान् वीरगन्धारकृत्यमोरम्भे वीरलेन्द्रें धर्मोयिकरकण्ठये भयनन्दायं कल्परायं श्रियगन्धारकृत्यमणिकुर्वान् वीरगन्धारकृत्यमोरम्भे वीरलेन्द्रें धर्मोयिकरकण्ठये श्रीरङ्गश्रिय अनुपद्रवामनुदिनं सहितशालिनी प्रवनं वन्दे देवदेव दिव्यमहिषीं अखिल जगन्मातरम् अस्मन्नजारविन्धकुजवज्रलाञ्छनं त्रिविक्रमत्वच्चरणाम्बुजद्वयं मदीयमूर्ध्नामलङ्करिष्यते बकुलाभरणं वन्दे जगदाभरणं यास्ते चित्रे विमालया अस्मद्गुरधरं मोक्ष्यमस्तु मे मुक्तिभूषणं प्रपन्नलोकैरवप्रसन्नताचिन्द्रिका क्षितारिहस्तमुद्रिका हठात् करोतु मे तमास्तेजो दधातु मयि मेधामयि प्रजा Yama
मनसा नित्यते